मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तम् अत्रिवरदं भुजशतकयुक्तम्। ॐ मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तम् अत्रिवरदं भुजशतकयुक्तम्। ॐ मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तम् अत्रिवरदं भुजशतकयुक्तम्। ॐ मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तम् अत्रिवरदं भुजशतकयुक्तम्। ॐ मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तम् अत्रिवरदं भुजशतकयुक्तम्। ॐ मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तम् अत्रिवरदं भुजशतकयुक्तम्। ॐ मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तम् अत्रिवरदं भुजशतकयुक्तम्। ॐ मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तम् अत्रिवरदं भुजशतकयुक्तम्। ॐ मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तम् अत्रिवरदं भुजशतकयुक्तम्। ॐ मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तम् अत्रिवरदं भुजशतकयुक्तम्। ॐ मालाकमण्डलुरधः करपद्मयुग्मे मध्यस्थपाणियुगले ढमरुत्रिशूले यस्यस्त ऊर्ध्वकरयोः शुभशङ्खचक्रे वन्दे तम् अत्रिवरदं भुजशतकयुक्तम्।